ताण्डवं दुण्डिं दण्डपाणिं च भैरवम् वन्दे काशीं गुहां गङ्गां भवानीं मणिकर्णिकाम्। शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारं प्रणमामि सदाशिवम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। ध्यानम् वन्दे शम्भुम् उमापतिं सुरगुरुं वन्दे जगत्कारणम् वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिम् वन्दे सूर्यशशाङ्कभग्निनयनं वन्दे मुकुन्दप्रियम् वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। कृपासमुद्रं सुमुखं त्रिनेत्रं जटाधरं पार्वती वामभागम् सदाशिवं रुद्रम् अनन्तरूपं चिदम्बरेशं हृदि भावयामि। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाय साम्बाय सगनाय ससूनवे सनन्दिने सगङ्गाय सवृषाय नमो नमः। महादेवं मगेशानं मगेश्वरम् उमापतिं महासेनगुरुं वन्दे महाभयनिवारणम्। ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः भयक्रोधमनक्लेशाः नश्यन्तु मम सर्वदा। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतत्क्षमस्व। जय जय करुणाब्धे श्रीमहादेव शम्भो। महादेव नमस्तेऽस्तु मन्मथार्ये नमोऽस्तु ते। अमृतेश नमस्तुभ्यम् आश्रितार्थप्रदायिने। वासुदेवः ततः स प्रयतो भूत्वा मम तात युधिष्ठिर प्राञ्जलिः प्राह विप्रर्षिल् नाम सङ्ग्रहमाडितः। उपमन्युः ब्रह्मप्रोक्तैः ऋषिप्रोक्तैः वेदवेदाङ्गसम्भवैः सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि रामभिः। महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा दण्डिना भक्त्या कृतैर्वेदकृतात्मना यतोक्तैः साधुभिः ख्यातैर्मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभम्। श्रुतैः सर्वात्र जगति ब्रह्मलोकावधारितैः सत्यैस्तत्परमं स्तोत्रं ब्रह्मप्रोक्तैः सनातनम्। वक्ष्ये यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरयैनं भवं देवं भक्तस्वं परमेश्वरम्। तेन ते श्रावयिष्यामि यत्तद्ब्रह्म सनातनम्। न शक्यं विस्तरात् कृत्स्नं वक्तुं सर्वस्य केनचित्। उक्तेनापि विभूतीनामपि वर्षशतैरपि यस्यादिमध्यमां तानि गम्यन्तेन सुरैरपि। कस्तस्य शक्नुयाद्वक्तुं गुणान् कार्त्स्न्येन माधव किन्तु देवस्य महतः संक्षिप्तार्थपदाक्षरम्। शक्तितश्चरितं वक्ष्ये। प्रसादात् तस्य धीमतः। अप्राप्य तु ततोऽनुज्ञाम् न शक्य स्तोतुमीश्वरः। यदा तेनाभ्यनुज्ञातस्तुतो वै स तदा मया अनादिनिधनस्याहम् जगद्योनेर्महात्मनः। नाम्नां किञ्चित् समुद्देशं वक्ष्यामि अव्यक्तयोनिनः। वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः। शृणु नाम्नां च यं कृष्ण यदुक्तं पद्मयोनिना। दशनामसहस्राणि यान्याह प्रपितामहः। तानि निर्मथ्य मनसा दध्नो घृतमिवोद्धृतम्। गिरेसारं यथा हेम पुष्पसारं यथा मधु। कृतासारं यथा मण्डं तथैतत्सारमुद्धृतम्। सर्वपापपहमिदं चतुर्वेदसमन्वितम्। प्रयत्नेनाधिगन्तव्यं धार्यं च प्रयतात्मना। माङ्गल्यं पौष्टिकं चैव रक्षोघ्नं पावनं महत्। इदं भक्ताय दातव्यं श्रद्धया अनास्तिकाय च। नाश्रद्धानरूपाय नास्तिकायाचितात्मने। यश्चाभ्यसूयते देवं कारणात्मानमीश्वरम्। स कृष्णनरकं याति सह पूर्वैः सहात्मजैः। इदं ध्यानम् इदं योगम् इदं ध्येयम् अनुत्तमम्। इदं जप्यम् इदं ज्ञानम् रहस्यम् इदमुत्तमम्। यं ज्ञात्वा हि अन्तकालेऽपि गच्छेत परमां गतिम्। पवित्रं मङ्गलं मेध्यं कल्याणम् इदमुत्तमम्। इदं ब्रह्म पुरा कृत्वा सर्वलोकपितामहः। सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत्। तदा प्रभृति च एवायम् ईश्वरस्य महात्मनः। स्तवराज इति ख्यातो जगति अमरपूजितः। ब्रह्मलोकादयं स्वर्गे स्तवराजो अवतारितः। यतस्तण्डिपुरा प्राप तेन तण्डीकृताभवत्। स्वर्गाश्चैवात्र भूलोकं तण्डिना हि अवतारितः। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम्। निगदिष्ये महाबाहो स्तवानामुत्तमं स्तवम्। ब्रह्मणामपि यद्ब्रह्म पराणामपि यत्परम्। तेजसामपि यत्तेजः तपसामपि यत्तपः। शान्तानामपि यः शान्तो द्युतीनामपि या द्युतिः। दान्तानामपि यो दान्तो धीमतामपि या च धीः। देवानामपि यो देवः ऋषीणामपि यस्तदृषिः। यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः। रुद्राणामपि यो रुद्रः प्रभा प्रभवतामपि। योगिनामपि यो योगी कारणानां च कारणम्। यतो लोकाः सम्भवन्ति न भवन्ति यतः पुनः। सर्वभूतात्मभूतस्य हरस्यामिततेजसः। अष्टोत्तरसहस्रं तु नाम्नां सर्वस्य मे शृणु। यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कामान् अवाप्स्यसि। स्थिरस्थानुप्रभुर्भीमः प्रवरो वरदो वरः। सर्वात्मा सर्वविख्यातः। सर्वः सर्वकरो भवः। जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः। हरश्च हरिनाक्षश्च सर्वभूतहरः प्रभुः। प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः। श्मशानवासी भगवान् गजरो गोचरोर्दनः। अभिवाद्यो महाकर्मा तपस्वी भूतभावनः। उन्मत्तवेषप्रच्छन्नः सर्वलोकप्रजापतिः। महारूपो महाकायो वृषरूपो महायशाः। महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः। लोकपालोऽन्तर्हितात्मा प्रसादो हयगर्धभिः। पवित्रं च महांश्चैव नियमो नियमाश्रितः। सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः। सहस्राक्षो विशालाक्ष सोमो नक्षत्रसाधकः। चन्द्रः सूर्यः शनिः केतुर्ग्रहो ग्रहपतिर्वरः। आदिरन्तो लयः कर्ता मृगबाणार्पणो नगः। महातपा घोरतपा अधीनोऽधीनसाधकः। संवत्सरकरो मन्त्रः प्रमाणं परमं तपः। योगी योज्यो महाबीजो महारेता महाबलः। सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः। दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः। विश्वरूपस्वयं श्रेष्ठो बलवीरो बलो गणः। गणकर्ता गणपति दिग्वासा काम एव च। मन्त्रवित् परमो मन्त्रः सर्वभावकरो हरः। कमण्डलुधरो धन्वी बाणहस्तः कपालवान्। अशनीशदग्नि खड्गी पट्टिशीसायुधी महान्। सुब्रहस्तः सुरूपश्च तेजस्तेजस्करो निधिः। उष्णिषी च सुवक्त्रश्च उदग्रो विनतस्तथा। दीर्घश्च हरिकेशश्च सुतीर्थकृष्ण एव च। शृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः। अजश्च बहुरूपश्च गङ्गाधारी कपर्द्यपि। ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्थलः। त्रिजडी चीरवासाश्च रुद्रसेनापतिर्विभुः। नक्तञ्चरोहश्चरश्च तिग्ममन्युः सुवर्चसः। गजः दैत्यः कालो लोकधान्ता गुणाकरः। सिंहशार्दूलरूपश्च व्याघ्रचर्माम्बरावृतः। कालयोगी महानाथः सर्वकामश्चतुष्पथः। निशाचरप्रतेचारी भूतचारी महेश्वरः। बहुभूतो बहुधरः स्वर्भानुरमितो गतिः। नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः। महाघोरतपःशूरो नित्यो नीहो निरालयः। सहस्रहस्तो विजयो व्यवसायो ह्यतन्धृतः। अधर्षणो धर्षणात्मा यज्ञः कामनाशकः। दक्षयागापहारी च सुसहो मध्यमस्तथा। तेजोपहारी बलः मुदितो ह्यजितो वरः। गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः। न्यग्रोधरूपो न्यग्रोधो वृक्षकर्णस्थितिर्विभुः। सुतीक्ष्णदशनश्चैव महाकायो महाननः। विश्वक्षेनो हरिर्यज्ञः। संयुगापीडवाहनः। तीक्ष्णतापश्च सहाया कर्मकालवित्। विष्णुप्रसादितो यज्ञः समुद्रो बडवामुखः। हुताशनसहायश्च प्रशान्तात्मा हुताशनः। उग्रतेजा महातेजा जन्यो विजयकालवित्। ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च। शिखी बुण्डी जटी ज्वाली मूर्तिजो मूर्धजो बली। वेणवी पणवी ताली कली कालकटङ्कटः। नक्षत्रविग्रहमधिल् गुणबुद्धिर्लयोगमः। प्रजापतिर्विश्वबाहुर्विभागः सर्वतोमुखः। विमोचनः सुसरणो हिरण्यकवचोद्भवः। मेघजो बलचारी च महीचारी स्तुतस्तथा। सर्वतूर्यविनोदी च सर्वतोद्यपरिग्रहः। व्यालरूपो गुहावासी गुहो माली तरङ्गवित्। त्रिदशश्रीकालधृक् कर्म सर्वबन्धविमोचनः। बन्धनस्त्वसुरेन्द्राणां युधि शत्रुविनाशनः। शाङ्ख्यप्रसादो दुर्वासास् सर्वसाधुनिषेवितः। प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित्। सर्ववासः सर्वचारी दुर्वासावासवोमरः। हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः। लोहिताक्षो महासश्च विजयाक्षो विशारदः। सङ्ग्रहो निग्रहः कर्ता सर्वचीरनिवासनः। मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः। सर्वकालप्रसादश्च सुबलो बलरूपभृत्। सर्वकामवरश्चैव सर्वदः सर्वतोमुखः। आकाशनिर्विरूपश्च निपातीयवशखगः। रौद्ररूपोऽंशुरादित्यो बहुरश्मिः सुवर्चसः। वसुवेगो महावेगो मनोवेगो निशाचरः। सर्ववासी श्रियावासी उपदेशकरोकरः। मुनिरात्मनिरालोकः सम्भग्नश्च सहस्रदः। पक्षे च पक्षरूपश्च अतिदीप्तो विशाम्पतिः। उन्मादो मदनः कामो अश्वथुर्तः करो यशः। वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः। सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः। भिक्षुश्च भिक्षुरूपश्च विपनो मृदुरव्ययः। महासेनो विशाखश्च षष्टिभागो गवाम्पतिः। वज्रहस्तश्च विष्कम्भी चमुस्तम्भन एव च। वृत्ता अवृत्तकरस्तालो मधुर्मधुकलोचनः। वाचस्पत्यो वाजसनो नित्यमाश्रितपूजितः। ब्रह्मचारी लोकचारी सर्वचारी विचारवित्। ईशान ईश्वरः कालो निशाचारी पिनाकवान्। निमित्तस्थो निमित्तं च नन्दिर्नन्दिकरो हरिः। नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः। भगहारी निगन्ता च कालो ब्रह्मा पितामहः। चतुर्मुखो महालिङ्ग चारुलिङ्गस्तथैव च। लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः। बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः। इतिहासः सकल्पश्च गौतमोत निशाकरः। दम्भो यदम्भो वैदम्भो वश्यो वशकरः कलिः। लोककर्ता पशुपतिर्। महाकर्ता ह्यनौषधः। अक्षरं परमं ब्रह्म बलवच्चक्र एव च। नीतिरनीति शुद्धात्मा शुद्धो मान्यो गतागतः। बहुप्रसादः सुस्वप्नो दर्पणो तत्त्वमित्रजित्। वेदकारो मन्त्रकारो विद्वान् समरमर्दनः। महामेघनिवासी च महाघोरो वशीकरः। अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः। वृषणः शङ्करो नित्यं वर्चस्वी धूमकेतनः। नीलस्तथाङ्गलुब्धश्च शोभणो निरवग्रहः। स्वस्तिदस्वस्ति भागश्च भागी भागकरो लघुः। उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः। कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनाम्। महापादो महाहस्तो महाकायो महायशाः। महामूर्धा महामात्रो महानेत्रो निशालयः। महान्धको महाकर्णो महोष्टश्च महाहनुः। महानासो महाकम्बुः महाग्रीवश्मशानभाक्। महावक्षा महोरस्को हि अन्तरात्मा मृणालयः। लम्बनो लम्बितोष्टश्च महामायपयोनिधिः। महादन्तो महादंष्ट्रो महाजिह्वो महामुखः। महानखो महारोमो महाकोशो महाजडः। प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः। स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः। वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः। गण्डली मेरुधामा च देवाधिपतिरेव च। अथर्वशीर्षसामास्य त्रिकुसहस्रामितेक्षणः। यजुः पादभुजो गुह्य प्रकाशो जङ्गमस्तथा। अमोघार्थप्रसादश्च अभिगम्यः सुदर्शनः। उपकारप्रियः सर्वः कनकः काञ्चनश्चविः। नाभिर्नन्दिकरो भावः पुष्करस्तपति स्थिरः। द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः। नक्तं कलिश्च कालश्च मकरः कालपूजितः। सगणो गणकारश्च भूतवाहनसारथिः। भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः। लोकपालस्तथा लोको महात्मा सर्वपूजितः। शुक्लस्त्रिशुक्लसम्पन्नः शुचिर्भूतनिषेवितः। आश्रमस्तक्रियावस्थो विश्वकर्ममतिर्वरः। विशालशाकसाम्प्रोष्टो अम्बुजालः सुनिश्चलः। कपिलः कपिशः शुक्ल आयुश्चैव परोपरः। गन्धर्वो हि अदितिस्ताक्ष्यः सुविज्ञेयः सुशारदः। परश्वतायुधो देव अनुकारी सुबान्धवः। तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः। उग्रो वंशकरो वंशो वंशनादो हि अनिन्दितः। सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः। बन्धनो बन्धकर्ता च सुबन्धनविमोचनः। स यज्ञारिः स कामारिर्महादंष्ट्रो महायुधः। बहुधा निन्दितः शर्वः शङ्करः शङ्करोदनः। अमरेशो महादेवो विश्वदेवः सुरारिः। अहिर्बुध्न्यो नीलाभश्च चेकितानो हविस्तथा। अजैकपाचक्कापाली त्रिशङ्कुरजितः शिवः। धन्वन्तरिर्धूमकेतुः स्कन्दो वैश्रवणस्तथा। धाता शक्रश्च विष्णुश्च मित्रस्वष्टा ध्रुवोधरः। प्रभावः सर्वगो वायुरर्यमा सविता रविः। उषङ्गुश्च विधाता च मान्धाता भूतभावनः विभुर्वर्णविभावी च सर्वकामगुणावहः। पद्मनाभो महागर्भश्चन्द्रवक्त्रो नीलो नलः बलवांशोपशान्तश्च पुराणपुण्यचञ्चुरी। कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः। देवदेवः सुखासक्तः सदसत्सर्वरत्नवित् कैलासगिरिवासी च हिमवद्गिरिसंश्रयः। कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वनिजो वर्धकी वृक्षो वकुलश्चन्दनच्छदः। सारग्रीवो महाजत्रुरलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थश्चन्दो व्याकरणोत्तरः। सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्तालो लोकहितस्तरुः। सारङ्गो नवचक्राङ्गः केतुमाली सुभावनः भूतालयो भूतपतिरहोरात्रम् अनिन्दितः। बाधिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो अश्वो भोजनप्राणधारणः। धृतिमान् मदिमान् दक्षः सत्कृतश्च युगाधिपः गोपालो गोपतिर्ग्रामो गोचर्मवसनो हरिः। हिरण्यबाहुश्च तथा गुहापालप्रवेशिनाम् प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः। गान्धारश्च सुवासश्च तपःशक्तो रतिर्नरः महागीतो महानृत्यो अप्सरो गणसेवितः। महाकेतुर्महाधातुर्नैकसानुचरश्चलः आवेदनीय आवेशः सर्वगन्धसुखावहः। तोरणस्तारणो वातः परिधिपतिखेचरः संयोगो वर्धनो वृद्धो अधिवृद्धो गुणाधिकः। नित्य आत्मसहायश्च देवासुरपतिपतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः। आषाढश्च शुषाधश्च ध्रुवोऽतः हरिणो हरः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापतः। शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्चरतयोगी च सर्वयोगी महाबलः। समाम्नायो समाम्नायस्तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः सुभाक्षो बहुकर्कशः। रत्नप्रभूतो रत्नाङ्गो महार्णवनिपानवित् मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः। आरोहणो अधिरोहश्च शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो युगकरो हरिः। युगरूपो महारूपो महानागहनो वदः न्यायनिर्वपनपादः पण्डितो यजलोपमः। बहुमालो महामालः शशिहरिसुलोचनः विस्तारो लवणकूपस्त्रियुगः सफलोदयः। त्रिलोचनो विषण्णाङ्गो मणिविद्धो जडाधरः बिन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सहः। निवेदनः सुखाजातः सुगन्धारो महाधनुः गन्धपाली च भगवानुत्तानः सर्वकर्मणाम् मन्थानो बहुलो वायुः सकलः सर्वलोचनः। तलस्तालकरस्ताली ऊर्ध्वसंहननो महान् क्षत्रं सुक्षत्रो विख्यातो लोकः सर्वाश्रयक्रमः। मुण्डो विरूपो विकृतो तण्डी कुण्डी विकुर्वणः हर्यक्षकगुभो वज्री शतजिह्वः सहस्रपाद सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः। सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गलः। ब्रह्मदण्डविनिर्माता शतग्निपाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः। गभस्तिर्ब्रह्मकृद्ब्रह्मी ब्रह्मविद्ब्राह्मणो गतिः। अनन्तरूपो नैकात्मा तिग्मतेजा स्वयंभुवः। ऊर्ध्वगात्मा पशुपतिर्वातरंहा मनोजवः। चन्दनी पद्मनालाग्रसुरभ्युत्तरणो नरः। कर्णिकार महास्रग्मी नीलमौलिपिनाकधृत्। उमापतिर्उमाकान्तो जाह्नवी भृगुमाधवः। वरो वराहो वरदो वरेण्यः सुमहास्मनः। महाप्रसादो दमनः शत्रुहाश्वेतपिङ्गलः। पीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत्। सर्वपार्श्वमुखस्त्रक्ष्यो धर्मसाधारणो वरः। चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः। साध्यर्षिर्वसुरादित्यो विवस्वान् सवितामृतः। व्याससर्गः सुसङ्क्षेपो विस्तरपर्ययो नरः। ऋतुः संवत्सरो मासः पक्षः सङ्ख्या समापनः। कलाकास्थालवा मात्रा मुहूर्ताः क्षपाक्षणाः। कश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यं तु निर्गमः। सदसद्व्यक्तम् अव्यक्तं पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। निर्वाणं ह्लादनश्चैव ब्रह्मलोकपरागतिः। देवासुरविनिर्माता देवासुरपरायणः। देवासुरगुरुर्देवो देवासुरनमस्कृतः। देवासुरमहामात्रो देवासुरगुणाश्रयः। देवासुरगणाध्यक्षो देवासुरगणाग्रणीः। देवादिदेवो देवर्षिर्देवासुरवरप्रदः। देवासुरेश्वरो विश्वो देवासुरमहेश्वरः। सर्वदेवमयोऽचिन्त्यो देवतात्मात्मसम्भवः। उद्भित्रिविक्रमो वैद्यो विरजो नीरजोमरः। ईड्यो हस्तीश्वरो व्याघ्रो देवर्सिंहो नरर्षभः। विबुधोऽग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः। सुयुक्तः शोभनो वज्री प्रासाणां प्रभवव्ययः। गुहः कान्तो निजः सर्गः पवित्रं सर्वपावनः। शृङ्गी शृङ्गप्रियो बभ्रुराजराजो निरामयः। अभिरामः सुरगणो विरामः सर्वसाधनः। ललाताक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः। स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः। सिद्धार्थः सिद्धभूतार्थो अचिन्त्यः सत्यव्रतः शुचिः। व्रताधिपः परं ब्रह्म भक्तानां परमागतिः। विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत्। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ भवाय देवाय नमः। ॐ सर्वाय देवाय नमः। ॐ ईशानाय देवाय नमः। ॐ पशुपतये देवाय नमः। ॐ रुद्राय देवाय नमः। ॐ उग्राय देवाय नमः। ॐ भीमाय देवाय नमः। ॐ महते देवाय नमः। ॐ शान्ति शान्ति शान्तिः। ॐ शान्ति शान्ति शान्तिः।